अथ श्रीरामद्वादशनामस्तोत्रम्। प्रथमं श्रीधरं विद्या, द्वितीयं रघुनायकं, तृतीयं रामचन्द्रं च, चतुर्थं रावणान्तकं, पञ्चमं लोकपूज्यं च, षष्ठमं जानकीपतिं, सप्तमं वासुदेवं च, श्रीरामं चाष्टमं तथा, नवमं जलदश्यामं, दशमं लक्ष्मणाग्रजम्, एकादशं च गोविन्दं, द्वादशं सेतुबन्धनम्। द्वादशैतानि नामानि यः पठेच्छध्यान्वितः। अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम्, अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणम्, ब्रह्महत्यासुरापानं गोहत्यादिनिवारणम्। सप्तवारं पठेन्नित्यं सर्वारिष्टनिवारणम्। ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः, अश्वमेधशतं पुण्यं ब्रह्मलोकं गमिष्यति। अथ श्रीरामद्वादशनामस्तोत्रम्। प्रथमं श्रीधरं विद्या, द्वितीयं रघुनायकं, तृतीयं रामचन्द्रं च, चतुर्थं रावणान्तकं, पञ्चमं लोकपूज्यं च, षष्ठमं जानकीपतिं, सप्तमं वासुदेवं च, श्रीरामं चाष्टमं तथा, नवमं जलदश्यामं, दशमं लक्ष्मणाग्रजम्, एकादशं च गोविन्दं, द्वादशं सेतुबन्धनम्। द्वादशैतानि नामानि यः पठेच्छध्यान्वितः। अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम्, अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणम्, ब्रह्महत्यासुरापानं गोहत्यादिनिवारणम्। सप्तवारं पठेन्नित्यं सर्वारिष्टनिवारणम्। ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः, अश्वमेधशतं पुण्यं ब्रह्मलोकं गमिष्यति। अथ श्रीरामद्वादशनामस्तोत्रम्। प्रथमं श्रीधरं विद्या, द्वितीयं रघुनायकं, तृतीयं रामचन्द्रं च, चतुर्थं रावणान्तकं, पञ्चमं लोकपूज्यं च, षष्ठमं जानकीपतिं, सप्तमं वासुदेवं च, श्रीरामं चाष्टमं तथा, नवमं जलदश्यामं, दशमं लक्ष्मणाग्रजम्, एकादशं च गोविन्दं, द्वादशं सेतुबन्धनम्। द्वादशैतानि नामानि यः पठेच्छध्यान्वितः। अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम्, अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणम्, ब्रह्महत्यासुरापानं गोहत्यादिनिवारणम्। सप्तवारं पठेन्नित्यं सर्वारिष्टनिवारणम्। ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः, अश्वमेधशतं पुण्यं ब्रह्मलोकं गमिष्यति। इति श्रीस्कन्दपुराणे उत्तरखण्डे श्री उमामहेश्वरसंवादे श्रीरामद्वादशनामस्तोत्रं सम्पूर्णम्।